शुक्रमसिञ्चोतिरसितेजोऽसि देवो मत्सवितोत्पुनः त्वच्छित्तेन पवित्रेण वशो सूर्यस्य रश्मिभिः नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च मधुमातारुदायते मधुक्षरन्ति सिन्धवः मान्भेर्नः सन्तोषति मधुनक्तमुदोषसि मधुमत्पार्थिवगुं व्रजः मधुज्योरः सनः पिता मधुमान्नो वनस्पतिर्मधुमागम अस्तु सूर्यः मान्भेर्गावो भवन्तु नः नमः शम्भवे च मयोपवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च स्वादुपवस्य दिव्याय जन्मने स्वादुरिन्द्राय सुगवीतुनाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमागुम् अदाभ्यः नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च या फलनेर्या अफला अपुष्पायाच्च पुष्पिणीः बृहस्पति प्रसूता स्थानो मुञ्चन्त्वगुं मसः